महानेव समर्थः स्यात् अर्थं साधयितुं महत् ऋते समुद्रादन्यः कः बिभर्ति वडवानलं सायिपादं समागम्य नान्यं दैवं समाश्रये गंगातीरं समासाद्य बुधः कूपं न वाञ्छति महाभये परित्राणम् अन्यतो न भवेदिति सायिमेव प्रपद्यन्ते जना शरणमातुराः नान्यं ततः पद्मपलाशलोचनात् दुःखच्छिदं तं मृगयामि कञ्चन अनन्यभावे निजधर्मभाविते मनस्यवस्थाप्य भजस्व सायिनम् आर्ता विषण्णा शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः सङ्कीर्त्य सायीश सुशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति आर्तानाम् आर्तिहन्तारं भीतानां भीतिनाशनं द्विषतां कालदण्डं तं सायिनाथं नमाम्यहं सरसीरुहसङ्काशं कुप्नीवाससमच्युतं ये नमस्यन्ति सायीशं न तेषां विद्यते भयम् स वै पतिः स्याद् कुतो भयस्वयं समन्ततः पाति भयातुरं जनं स एक एवेतरथामिथो भयं नैवात्मलाभादधिमन्यते परं सायि कृष्णकृपालुस्त्वम् अगतीनां गतिर्भवान् सदा दुःखेषु मग्नानां त्राता त्वं पुरुषोत्तम अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम् उपकारिषु यः साधुः साधुत्वे तस्य को गुणः अपकारिषु यः साधुः स साधुः सद्भिरुच्यते तप्यन्ते लोकतापेन साधवः प्रायशो जनाः परमाराधनं तद्धि पुरुषस्याखिलात्मनः भक्तस्य सुलभः सायी सर्वदा निकटे वसन् स हि भक्तपराधीनः तस्मिन् प्रीतेऽखिलं लभेत् एष निष्कण्टकः पन्थाः यत्र सायेतु पूज्यते धावन्निर्मील्यवानेत्रे न स्खलेन्न पतेदिहाम् साध्रीचीनो ह्ययं लोके पन्था क्षेमो कुतो भयः सुशीला साधवो यत्र सायीनाथपरायणाः स्त्रीः सर्वा यस्य वै माता जनाः सर्वे च बान्धवाः वित्तं लोष्टसमं यस्य सायिनाथं नमामि तं जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः नमामि साई गुरुपादपङ्कजं करोमि बाबा तव पूजनं वयं वदामि साई शुभनाम निर्मलं स्मरामि बाबा तव तत्त्वमव्ययं सच्चिदानन्दरूपाय भक्तानुग्रहकारिणे शिरडिन्यस्तैकदेहाय साईशाय नमो नमः मृत्युञ्जयाय रुद्राय सर्वदाय च विष्णवे स्रष्ट्रे च त्रिस्वरूपाय साईनाथाय ते नमः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं साईशं भूयो भूयो नमाम्यहं गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुरेव महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः गुरुः पिता गुरुर्माता गुरुरेव परशिवः शिवे रुष्टे गुरुस्त्राता गुरौरुष्टे न कश्चन अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः सर्वश्रुतिशिरोरत्नविराजितशुभाङ्ग्रये वेदान्ताम्बुजसूर्याय तस्मै श्रीगुरवे नमः यस्य स्मरणमात्रेण ज्ञानमुत्पद्यते स्वयं स एव सर्वसम्पत्तिः तस्मै श्रीगुरवे नमः चैतन्यं शाश्वतं शान्तं व्योमातीतं निरञ्जनं बिन्दुनादकलातीतं तस्मै श्रीगुरवे नमः ज्ञानशक्तिसमारूढं तत्त्वमाला विभूषितं भुक्तिमुक्तिप्रदातारं तस्मै श्रीगुरवे नमः अनेकजन्मसम्प्राप्त कर्मबन्धविदाहकः स्वात्मज्ञानप्रभावेन तस्मै श्रीगुरवे नमः मन्नाथ श्रीजगन्नाथो मद्गुरु श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः ओं नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय साईनाथाय ते नमः वायुर्यमोऽग्निः वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते
नमः पुरस्तात् अथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः। नमस्तुभ्यं भगवते वासुदेवाय वेधसे सर्वभूताधिवासाय शायिने बृहते नमः। सर्वभूताधिशान्ताय सायिने बृहते नमः। यत्कीर्तनं यत्स्मरणं यदीक्षणं यद्वन्दनं यत्श्रवणं यदर्हणं लोकस्य सद्यः विधुनोति कल्मषं तस्मै सुभद्रश्रवसे नमो नमः। तत्सायिनाथ प्रभवे नमो नमः। नमो किंचन वित्ताय निवृत्त गुणवृत्तये आत्मा रामाय शांताय कैवल्य पतये नमः। नमस्ते बहुरूपाय ह्यरूपाय नमो नमः। सर्वैकाद्भुतरूपाय निर्गुणाय गुणात्मने नमस्ते लोकनाथाय परमज्ञानरूपिणे सद्भक्त जनवात्सल्य राशये मंगलात्मने हृत्पद्मनिलयो ज्ञानं दूरस्थैव भाति यः प्रमाणातीतसद्भावं तं वन्दे ज्ञानसाक्षिणम्। नमः परमकल्याण नमस्ते विश्वमंगल साईनाथाय कृष्णाय सत्यधर्माय ते नमः। नमोऽस्तु ते महायोगिन् प्रपन्नमनुषाधिमां यथा त्वच्चरणाम्भोज अतिस्यादनपायिनी अप्रमेय हरे। साई कृष्ण दामोदराच्युता गोविंदानंद सर्वेशा वासुदेवा नमोस्तुते। यज्ञेशाच्युत गोविंदा साईनाथ महेश्वरा कृष्ण विष्णु हृषिकेशा वासुदेव नमोस्तुते। नमः श्री साईनाथाय ब्रह्मणे अनंतमूर्तये योगेश्वराय योगाय त्वामहं शरणं गतः। नमः परमकल्याणं नमस्ते विश्वभावनं साईनाथाय शांताय नमः श्री शिरडिवासिने साईने वासुदेवाय शंभवे परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः। सर्वलोकशरण्याय साईशाय महात्मने प्रणामं ये प्रकुर्वन्ति तेभ्यो नित्यं नमो नमः। किं कार्यं बहुभिर्मन्त्रैः साई भक्तेर्न चेद्यदि। ओं नमः साईनाथाय मंत्र सर्वार्थसाधकः जिह्वाग्रे सततं प्रणृत्यतु मुदा ते नाम मे मोक्षदम्। मध्ये तव दृष्टिरीश कृपया स्वैरं तदा क्रीडतु नित्यं मे हृदि मंगला च परमामूर्तिश्च ते वर्ततां। साई दत्तगुरो शिरस्तव पदे मे सर्वदा लुट्यतु। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्ते चरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारः साईशं प्रति गच्छति। कामोकार्षीन्नमो नमः। कामोकार्षीत् कामः करोति नाहं करोमि कामः कर्ता नाहं कर्ता कामः कारयिता नाहं कारयिता एष ते कामकामाय स्वाहा। मन्युरकार्षीन् नमो नमः। मन्युरकार्षीत् मन्युः करोति नाहं करोमि मन्युः कर्ता नाहं कर्ता मन्युः कारयिता नाहं कारयिता एष ते मन्यो मन्यवे स्वाहा। ओं तद्ब्रह्म ओं तद्वायुः ओं तदात्मा ओं तत्सत्यं ओं तत्सर्वं ओं तद्गुरवे नमः। अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारः त्वमिन्द्रस्त्वं ब्रह्मस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रज्ञापतिस्त्वं तदाप आपो ज्योतिरसोमृतं ब्रह्म भूर्भुवस्वरों। श्री साई साई जनरंजन साई साई श्री साई साई सकलाश्रय साई साई श्री साई साई गतिदायक साई साई श्री साई साई शरणं भव साई साई। श्री साईनाथ चरणौ मनसा स्मरामि श्री साईनाथ चरणौ वचसा गृणामि श्री साईनाथ चरणौ शिरसा नमामि श्री साईनाथ चरणौ शरणं प्रपद्ये। माता साई मत्पिता साईनाथः स्वामी साई मत्सखा साईनाथः सर्वस्वं मे साईनाथो दयालुः नान्यं जाने नैव जाने न जाने प्रेमाभिरामं प्रणतारि भीमं राजीवनेत्रं सुकृतैः सुलभ्यं कार्यार्थरूपं करुणाकरं तं श्री साईनाथं शरणं प्रपद्ये। श्री साईनाथं नतमातृतातं श्री साईरामं समवाप्तकामं श्री साईदेवं भवसिन्धुनावं श्री साईचन्द्रं शरणं प्रपद्ये। तमेव शरणं गच्छ सर्वभावेन साईनं
तत्प्रसादात् परं शान्तिं स्थानं प्राप्स्यसि शाश्वतं। सर्वधर्मान् परित्यज्य साईशं शरणं व्रज, साई त्वं सर्वपापेभ्यो मोक्षयिष्यति मा शुचः। किं वा नेन धनेन वाजिकरिभिः प्राप्तेन राज्येन किं वा पुत्रकलत्रमित्रपशुभिः देहेन गेहेन किं ज्ञात्वैतत् क्षणभङ्गुरं सपदिरे त्याज्यं मनो दूरतः स्वात्मार्थं गुरुवाक्यतो भज भज श्रीसाईनाथं प्रभुं यच्चिन्तितं तदिह दूरतरं प्रयाति यच्चेतसा न गणितं तदिहाभ्युपैति इत्थं विधेर्विधि विपर्ययमाकलय्य सन्तस्तु साई चरणं शरणं व्रजन्ति। अवश्यं भावि भावानां प्रतीकारो भवेद्यदि तथा दुःखैर्न लिप्येरन् नळराम युधिष्ठिराः सुखस्य दुःखस्य न कोऽपि दाता परो ददातीति कुबुद्धिरेषा अहं करोमीति वृथाभिमानः स्वकर्मसूत्र ग्रथितो हि लोकः यत्र धर्मसुतो राजा गदा पाणिर्वृकोदरः कृष्णोऽस्त्री गाण्डीवं चापं सुहृत्कृष्णः ततो विपत् आयुर्नश्यति पश्यतां प्रतिदिनं याति क्षयं यौवनं प्रत्यायान्ति गताः पुनर्न दिवसाः कालो जगद्भक्षकः लक्ष्मीस्तोयतरङ्गभङ्गचपला विद्युच्चलं जीवितं तस्मात् त्वां शरणागतं शरणदं साईश रक्षाधुना रोगास्तुदन्ति सततं प्रचलं शरीरं कामादयोऽप्यनुदिनं प्रदहन्ति चित्तं मृत्युश्च नृत्यति सदा कलयन् दिनानि तस्मात् त्वमद्य शरणं मम साईनाथ देहो विनश्यति सदा परिणामशीलः चित्तं च खिद्यति सदा विषयानुरागी बुद्धिः सदा हि रमते विषयेषु नान्तं तस्मात् त्वमद्य शरणं मम साईनाथ आयुर्विनश्यति यथा मघटस्ततेयं विद्युत्प्रभेव चपला नवयौवनश्रीः वृद्धा प्रधावति यथा मृगराजपत्नी तस्मात् त्वमद्य शरणं मम साईनाथ सत्संगतिर्हि विदिता तव भक्तिहेतुः साप्यद्य नास्ति बत पंडितमानिनो मे तामन्तरेण न हि सा क्वच बोधवार्ता तस्मात् त्वमेव शरणं मम साईनाथ दृष्टिर्न भूतविषया समताभिधाना वैषम्यमेव तदीयं विषयीकरोति शान्तिः कुतो मम भवेत् समता न चेत् स्यात् तस्मात् त्वमद्य शरणं मम साई देव नेत्रादिकं मम बहिर्विषयेषु सक्तं नान्तर्मुखं भवति तान् अविहाय तस्य क्वान्तर्मुखं त्वम् अपहाय सुखस्य वार्ता तस्मात् त्वमद्य शरणं गुरुदेव साई ज्ञानं यथा मम भवेत् कृपया गुरूणां सेवां तथा न विधिना करवं हि तेषां सेवापि साधनतया विधिता अस्ति चित्ते तस्मात् त्वमद्य शरणं मम साईनाथ साईश शंकर हरे गिरिजेश मेश शंभो जनार्दन गिरीश मुकुंद बाबा नान्या गतिर्मम तु ते चरणं विहाय तस्मात् प्रभो मम गतिः कृपया विधेया विवेको वैराग्यं न च शमदमाद्या षडपरे मुमुक्षा मे नास्ति प्रभवति कथं ज्ञानमलम् अतः संसाराब्देः तरणसरणिं माम् उपदिशन् स्वबुद्धिं श्रौतीं मे वितर भगवंस्त्वं हि कृपया अच्युतानन्त गोविन्द साईश नाम भेषजात् नश्यन्ति सकला रोगाः सत्यं सत्यं वदाम्यहं शरीरं तु नवच्छिद्रं व्याधिग्रस्तं भवेद्यदि औषधं स्याद् उदीतीर्थं वैद्य साई महेश्वरः वैद्य साईश्वरो हरिः धर्मात्मा सत्यसन्धश्च साई नारायणो यदि पौरुषे च प्रतिद्वन्द्वः उदित्वं नाशयामयं जहि दुःखं शुभं कुरु त्वमेकः क्लेशदस्तेषाम् अनासन्नपदां तव
त्वमेकः किल लोकानां क्लिष्टानां क्लेशनाशनः विपदः सन्तु न शश्वत् तत्र तत्र जगद्गुरो भवतो दर्शनं यत् स्यात् अपुनर्भवदर्शनं माता ददाति चैरण्डं शिशोरारोग्यकारणं तथा दुःखं च साईशः भक्तमङ्गलकारणं परमोऽनुग्रहो दण्डः भृत्येषु प्रभुणार्पितः बाला वयं न जानीमः बुद्धिं धैर्यं च देहिनः न तेस्ति वध्यो न च रक्षणीयः नोपेक्षणीयादरणीयपक्षः हथापि सर्गस्थिति संयमार्तं धत्से रजसत्वतमांसि लोके अहं भवन्नाम गृणन् कृतार्थः चरामि सर्वत्र कथां च वक्ष्यन् मुमूर्षमाणस्य विमुक्तये वै दिशामि मन्त्र स्तव साई नाम अनेक जन्म संस्कारात् सद्गुरु सेव्यते बुधैः संतुष्ट श्री गुरुदेवः स्वात्मरूपं प्रदर्शयेत् तान्येव तेभिरूपाणि रूपाणि भगवंस्तव यानि यानि च रोचन्ते स्वजनानामरूपिणः नृणां जन्मसहस्रेण भक्त्यां प्रीतिर्हि जायते कलौ भक्तिः कलौ भक्त्या साई कृष्णः पुरस्थितः मंत्रे तीर्थे द्विजे देवे दैवज्ञे भेषजे गुरौ यादृशी भावना यस्य सिद्धिर्भवति तादृशी प्रगायतः स्ववीर्याणि साईनाथः प्रियश्रवाः आहूतैव मे शीघ्रं दर्शनं याति चेतसि ध्यायतः चरणाम्बोजं भावनिर्वृतचेतसः औत्कण्ठ्याश्रुकलाक्षस्य मेन्तः सायि प्रकाशते सत्वं नो दर्शयात्मानम् अस्मत्करणगोचरं प्रपन्नानां दिदृक्षूणां सस्मितं ते मुखाम्बुजं तैस्तैः स्वेच्छादृतैर्रूपैः काले काले स्वयं विभो कर्म दुर्विपहं यन्नो भगवन् तत्करोषिः योऽनुग्रहार्थं भजतां स्वपादम् अनामरूपो भगवान् अनन्तः नामानि रूपाणि सुजन्मकर्मभिः भेजे समह्यं परमः प्रसीदतु एको विष्णुर्महद्भूतं पृथक् भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः अन्तः प्रविश्य भूतानि यो बिभर्त्यात्मकेतुभिः अन्तर्यामीश्वरः साक्षात् पातु नो यद्वशे स्फुटं यथा हि भूतेषु चराचरेषु मह्यादयो योनिषु भान्ति नाना एवं भवान् केवल आत्मयोनिषु आत्मात्मतन्त्रो बहुधा विभाति सृजस्यथो लुम्पसि पासि विश्वं रजस्तमसत्त्वगुणैः स्वशक्तिभिः न बध्यसे तद्गुणकर्मभिर्वा ज्ञानात्मनस्ते क्व च बन्धहेतुः देहाद्युपाधेरनिरूपितत्वात् भवो न साक्षान्नभिदात्मनः स्यात् अतो न बन्धस्तव नैव मोक्षः स्यातां निकामस्त्वयि नो विवेकः दृष्ट्या जनार्दन भवानिह शिरडिवासी योगेश्वरैरपि दुरापगतिः सुरेशैः छिन्ध्याशुनः सुतकळत्र धनाप्तगेह देहादिमोहरशनां भवदीयमायां साई सत्यं परं ब्रह्म तस्मादन्यो न विद्यते तस्मात् साई स्वरूपं हि सत्यं सत्यमिदं जगत् साईनाथ परा वेदा साईनाथ परा मखाः साईनाथ परा योगाः साईनाथ परा क्रियाः साईनाथ परं ज्ञानं साईनाथ परं तपः साईनाथ परो धर्मः साईनाथ परा गतिः यल्लाभान्ना परं लाभः यस्सुखान्ना परं सुखं यज्ञानान्ना परं ज्ञानं तत्सायीत्यवधारयेत् यद्दृष्ट्वा न परं दृश्यं यद्भूत्वा न पुनर्भवः यज्ञात्वा न परं ज्ञेयं तत्सायीत्यवधारयेत् यत्सायि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन न सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितस्वयं भूषणायुधलिङ्गाख्या धत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञः साई देवराट् पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षुर्ध्वमधः समन्तात् अन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजाः
न सायी देवभक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते अप्यहं जीवितं जह्यां न तु भक्तं समाश्रितं वाचं कस्मै प्रतिश्रुत्य न त्यजेयम् अरक्षितं वर्तमाने मयि ह्यत्र कस्माद्धेतोर्भवेद्भयम् अनृतं नोक्तपूर्वं मे न च वक्ष्ये कदाचन अभावमन्नवस्त्राणां न मे भक्तगृहे भवेत् तस्य गेहकुटुम्बानां व्याघ्रोऽहं पालने सदा सकृदेव प्रपन्नाय तवास्मीति च याचते अभयं सर्वभूतेभ्यो ददामीति व्रतं मम दीक्षितप्रतिजानीहि न मे भक्तः प्रणश्यति समाश्रितं प्रतिश्रुत्य न वाचं मञ्जयाम्यहम् युवती मुखलावण्यं दृष्ट्वा दर्शनलालसः जातस्त्वं मोहवैक्लव्यं नानामार्गं सतां शृणु कुरूपो वा सरूपो वा पुमां स्त्री कुक्कुटो मृगः यद्यत् पश्यसि नेत्राभ्यां चैतन्यम् इति भावय बाह्यदृष्ट्या भवेन्मोहः अन्तः सत्यमवेहि तत् आवृत्तचक्षुषा पश्य सर्वमीशमयं जगत् दृष्टा चेत् अतिलावण्या मनस्येतत् विचारय यस्सृजेत् हृदयग्राहीं कीदृशीं हि सः त्यजन्तु बान्धवाः सर्वे निन्दन्तु गुरवो जनाः तथापि परमानन्दः सायीशो मम जीवनम् एकं शास्त्रं साईनाथस्य सूक्तम् एको देवो साईनाथो ममैव एकं मन्त्रं साईनाथस्य नाम कर्माप्येकं साईदेवस्य सेवा चित्तं नैव निवर्तते क्षणमपि श्री साई पादाम्बुजात् निन्दन्तु प्रियबान्धवा गुरुजना गृह्णन्तु मुञ्चन्तु वा दुर्वारं परिघोषयन्तु मनुजा वंशे कलङ्कोऽस्तु वा तादृक् प्रेम भरानुरागमधुना मत्तायमानं तु मे सत्यं ब्रवीमि मनुजाः स्वयमूर्ध्वबाहुः य साई कृष्ण नरसिंह जनार्दनेति जीवो जपत्यनुदिनं मरणिरणे वा पाषाणकाष्ठसदृशं सददात्यभीष्टं साईश्वराय नम इत्यमुमेव मन्त्रं संसारघोरविषनिर्हरणाय नित्यं शृण्वन्तु भव्यमतयो यतयोऽनुरागात् उच्चैस्तराम् उपदिशाम्यहमूर्ध्वबाहुः हे मर्त्याः परमं हितं शृणुतवों वक्ष्यामि संक्षेपतः संसारार्णवमापदुर्मि बहुलं सम्यक् प्रविश्य स्थिताः नानाज्ञानमपास्य चेतसि नमः श्री साईनाथाय सन्ने मन्त्रं सप्रणवं प्रणामसहितं प्रावर्तय ध्वं मुहुः अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर अनायासेन मरणं विना दैन्येन जीवनं दिहि मे कृपया साई त्वयि भक्तिम् अचञ्चलां वरं न याचे प्रभुनाथ युष्मते पादाब्जभक्तिः सततं ममास्तु इदं प्रियं नाथ वरं प्रयाचे पुनः पुनस्त्वाम् इदमेव याचे साईनाथे सदा भक्तिः साई भक्तिः भवे भवे सदा भूयात् सदा भूयात् सुनिश्चला साई त्वदीय पदपङ्कज पञ्जरान्तः अद्यैव मे विशतो मानसराजहंसः प्राणप्रयाणसमये कफवातपित्तैः कण्ठावरोधनविधौ स्मरणं कुतस्ते ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते त्वं न स्वचक्षुः परिदेहि शक्त्या देवक्रियार्थे यदनुग्रहाणां भवजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितृकळत्र त्राणभारार्दितानां विषमविषयतो ये मज्जताम् अप्लवानां भवति शरणमेकः साईनाथो नराणां शङ्खचक्रगदापाणे द्वारकाणिलयाच्युत साईश पुण्डरीकाक्ष रक्ष मां शरणागतं मा भैर्मन्दमनो विचिन्त्य बहुधा यामि स्थिरं यातनाः नैवामी प्रभवन्ति परिपवः स्वामी न किं साईराट् आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व साईश्वरं लोकस्य व्यसनापनोदनकरो दासस्य किं न क्षमः भोजनाच्छादने चिन्तां वृथा कुर्वन्ति वै जनाः योऽसौ विश्वंभरः साई स भक्तान् किमुपेक्षते नाथेन पुरुषोत्तमे त्रिजगताम् एकाधिपे चेतसां सेव्ये स्वस्य पदस्य दातरि विभौ
सा ईश्वरे तिष्ठति यं कञ्चित् पुरुषाधमं लवबलं साराख्यम् अल्पार्थदं सेवायै मृगयामहे नरमहो मूढावराका वयं पुरुषार्थत्रयाविष्टाः पुरुषा पशमो यथा मोक्षार्थी पुरुषश्रेष्ठः तस्मान् मोक्षं समाश्रय यत्र योगेश्वरः साई यत्र भक्तस्तदाश्रयः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम स्मृते सकलकल्याणभाजनं यत्र जायते साईशं तमजं नित्यं व्रजामि शरणं हरिं दीनं हीनं सेवया दैवगत्या पापैस्तापैः पूरितं मे शरीरं लोभाक्रान्तं शोकमोहादिविद्धं तस्माद्दृष्ट्या पाहि मां साईनाथ कीटेषु पक्षिषु मृगेषु सरीसृपेषु रक्षः पिशाचमनुजेष्वपि यत्र यत्र जातस्य मे भवतु साई तव प्रसादात् त्वय्येव भक्तिरचला व्यभिचारिणी च साई योनिसहस्रेषु येषु येषु व्रजाम्यहं तेषु तेषु अचला भक्तिः अच्युतास्तु सदा त्वयि साईशमूर्ध्ना प्रणिपत्य याचे भवन्तमेकान्तमियन्तमर्थम् अविस्मृतिस्त्वच्चरणारविन्दे भवे भवे मेस्तु तव प्रसादात् या प्रीतिरविवेकानां विषयेष्वणपायिनी साई त्वं स्मरतः सा मे हृदयान्मापसर्पतु न मय्या वेशितधियां कामः कामाय कल्पते भर्जिता क्वथिता दाना प्रायो बीजाय नेशते यत्साई प्रणिपातधूलिधवलं तद्वै शिरस्याच्छुभम् ते नेत्रे तमसोज्झिते सुरुचिरे याभ्यां गुरुर्दृश्यते सा बुद्धिर्विमला च शङ्खधवला सायी पदध्यायिनी सा जिह्वामृतवर्षिणी प्रतिपदं यास्तौति साईश्वरं ते वेदसिद्धपरिगीतपवित्रगाथा ये साधवः समदृशो भगवत्प्रपन्नाः तान्नोपसीदतं हरेर्गदयाभिगुप्तान् नैषां वयं न च वयः प्रभवाम दण्डे न कामयेन्यं तव पादसेवनात् अकिञ्चन प्रार्थ्यतमाद्वरं विभो आराध्यकस्त्वां ह्यपवर्गतं हरे वृणीतार्यो वरमात्मबन्धनं तस्माद्विसृज्याशिषयीश सर्वतो रजस्तमस्सत्त्वगुणानुबन्धनाः निरञ्जनं निर्गुणमद्वयं परं त्वां ज्ञाप्तिमात्रं पुरुषं व्रजाम्यहम् संसारे किं सारं सत्यमुत्तरार्धमेव शेषसायिनि किं सारम् उत्तरार्धमेव सायीं शेषसायीं विना तेन शेष एव न हीश्वरः शसयोः किल नो भेदं सायी साख्य पदं ध्रुवं नमः श्री साईनाथाय मोहतन्द्राविनाशिने गुरवे बुद्धिबोधाय बोधमात्रस्वरूपिणे कस्त्वं कोऽहं कुतः कुत्र तत्त्वमेतद्विचारय इत्थमुक्तस्य साईशः धियो यो नः प्रचोदयात् गुरोः कृपां विना न स्यात् आत्मना ह्यात्मदर्शनं तस्मात् कारुण्यभावेन स्वात्मरूपं प्रदर्शय आदिमध्यावसानेषु यशुद्धात्मप्रसादजः देहेन्द्रियमनातीतः ब्रह्मानन्द इति रीतः नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयन् न मां छिन्दन्ति शस्त्राणि न मां दहति पावकः न च मां क्लेदयन्त्यापः न शोषयति मारुतः अच्छेद्योऽहम् अदाह्योऽहम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽहं सनातनः नाहं जातो जन्म मृत्युः कुतो मे नाहं प्राणाः क्षुत्पिपासे कुतो मे नाहं चित्तं शोकमोहो कुतो मे नाहं कर्ता बन्धमोक्षौ कुतो मे अहमात्मा हि चान्दोर्कर् सर्वभूताशयस्थितः पिपीलिका मुखेनादि मक्षिकादिमुखेन च
नाहं देहो नेन्द्रियाण्यन्तरङ्गः नाहङ्कारः प्राणवर्गो न बुद्धिः धारापत्यक्षेत्रवित्तादिदूरः साक्षी नित्यः प्रत्यगात्मा शिवोऽहं मनोबुद्ध्यहङ्कारचित्तादीनाहं न च श्रोत्रजिह्वे न च घ्राणनेत्रे न च व्योमभूमिः न तेजो न वायुः चिदानन्दरूपः शिवोऽहं शिवोऽहम् अहं निर्विकल्पो निराकाररूपः विभुर्व्याप्य सर्वत्र सर्वेन्द्रियाणि सदा मे समत्वं न मुक्तिर्न बन्धः चिदानन्दरूप शिवोऽहं शिवोऽहम् अन्तरे को बहिर्नाना अन्तर्बोधो बहिर्जडः अन्तस्त्यागी बहिस्सङ्गी लोकेऽस्मिन् विहराम्यहं कमलेऽहं स्थितो बिन्दुः उदेशित्वं महारवे कमलं मे समुद्धृत्य सागरे मां निवेशय ओम घृणि सूर्य आदित्यः उदेति स प्रभाकरः ज्योतिष्मन्तं पयोराशिं बिन्दुर्याति हि तज्जलं बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च साईश स्मरणात् भवेत् ध्यायन्ति ये साईमनन्तमव्ययं हृत्पद्ममध्ये सततं व्यवस्थितं समाश्रितानां सतता भयप्रदं ते यान्ति सिद्धिं परमां च वैष्णवीम् इदं पवित्रम् आयुष्यं पुण्यं पापप्रणाशनं यः पठेत् शृणुयाद्वापि अन्वहं भक्तिपूर्वकं कठैः पापैः विमुक्तः सन् स्थितप्रज्ञः चरेत् सुखं सा ईशपालनात् क्षिप्रं सर्वार्थं साधयेत् ध्रुवम् विश्वेश्वरमजं देवं जगतः प्रभवाव्ययं सायीति ये भजन्ति न ते यान्ति पराभवं करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विदितम् अविदितं वा सर्वमेतत् क्षमस्व जय जय करुणाब्धे श्री महादेव साई सर्वेत्र सुखिनः सन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखमाप्नुयात् इति श्री साईनाथ मननं सम्पूर्णम्।